तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाच्यो दृढो रतः चारित्र्येण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैकप्रियदर्शनः आत्मवान् को जितक्रोधो द्युतिमान् को न सूयकः कश्च बिभ्यति देवाश्च जातुर्रोषः संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विदं ननम् श्रुत्वा चैतच्चिरोकृत्नो वाल्मीकिर्नारदो वचः सूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत् बहवो दुर्लभास्तेव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्त श्रूयतां नरः इक्ष्वाकुवंश प्रभव रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो युतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कंबुग्रीवो महाहनुः महोरस्को महेश्वासो गूढशत्रुररिन्द्रमः आजानुबाहु सुसुराः सुराटसुविक्रमः समविभक्ताङ्गः सिद्धवर्णप्रतापवान्